अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः ततः प्रमुखाः वार्ताः पश्चात् साम्प्रतं विस्तृतीकृताः वार्ताः। अद्य संसद् भवन परिसरे सञ्जातस्य कायरतापूर्णस्य आतङ्कि समाक्रमणस्य 24तमी वर्षपूर्तिः अस्ति। अद्यतः 24 वर्षपूर्वम् एकाधिक-द्विसहस्रतमाब्दे भारतीय लोकतन्त्रस्य मन्दिरम् आतङ्किभिः आक्रान्तमासीत्, यद्धि संसद् भवने सन्नद्ध सुरक्षाबलैः विफलीकृतम् आसीत्। तत्र सुरक्षाबलैः 5 पाकिस्तानातङ्किनः तत्रैव व्यापादिताः आसन्। अथापि सुरक्षाबलस्य संसदः च नैके कर्मचारिभिः स्वप्राणाः समर्पिताः। अस्माकं तेषां वीराणां स्मृतौ एव प्रतिवर्षं डिसेम्बर् मासिके 13 दिनाङ्के विशेषतः अस्य कार्यक्रमस्य आयोजनं विधीयते। एतस्मिन् कार्यक्रमे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी अथ अन्ये अपि गणमान्याः सम्मिलिताः भविष्यन्ति। तत्र च श्रद्धाञ्जलिं समर्पयिष्यन्ति। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अद्य छत्तीसगढ़स्य जगदलपुर यात्रायै गच्छेत्, यत्र असौ बस्तर ओलम्पिक इत्येतस्य समापन समारोहं सम्बोधयेत्। एतद्वर्षे बस्तर ओलम्पिक इत्येतस्मिन् बस्तर संभागस्य 7 जनपदानां प्रायः 35% क्रीडकाः नुआबाट इत्येतस्य च दलस्य 61,700 प्रतिभागिनः भागं गृह्णन्ति, यस्मिन् आत्मसमर्पणं कृतवतां नक्सल माओवाद हिंसा प्रभावित परिवाराणां सदस्याः अपि सम्मिलिताः सन्ति। अस्यां क्रीडायां विगतवर्षापेक्षया एतद्वर्षे प्रतिभागिनां संख्या 3.92 लक्षं प्राप्ता, यत्र 2.27 लक्षाधिकाः महिलाः सन्ति। तत्रैव केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अथ राष्ट्रीय स्वयं सेवक संघस्य प्रमुखः मोहन भागवतः अंडमान निकोबार द्वीप समूहस्य यात्रायां स्तः। उभौ अपि गतदिने दक्षिण अंडमानस्य व्योदनावाद पब्लिक गार्डन इत्यत्र विनायक दामोदर सावरकर वर्यस्य प्रतिमायाः अनावरणं कृतवन्तौ। एतेन सममेव गृहमंत्री अमित शाहः अथ राष्ट्रीय स्वयं सेवक संघस्य प्रमुखः डॉक्टर मोहन भागवतः सम्मिल्य तत्र रुद्राक्षपादकमपि आरोपितवन्तौ। निर्वाचनायोगः पश्चिमबंगाले कार्यरत निर्वाचनाधिकारिणां सुरक्षां सुनिश्चेतुं पत्रं प्रवर्तितवान्। पत्रे स्पष्टतया निर्देशः अस्ति यत् बंगालराज्ये SIR इत्येतस्मिन् कर्मणि रतेषु निर्वाचनाधिकारिषु BLO इत्येतेषु पदाधिकारिषु च यदि आक्रमणं भवति तर्हि तत्कालमेव FIR इति प्राथमिकी भविष्यति। अग्रे भाजपा इत्येतस्य दलस्य अध्यक्षः JP नड्डा हिमाचल यात्रा प्रसंगे शिमला नगरं प्राप्तवान्। तत्र असौ अद्य विभिन्नेषु कार्यक्रमेषु सहभागितां कुर्यात्। सममेव JP नड्डा माजाथाई इत्याख्ये ग्रामे भाजपा प्रदेश कार्यालयस्य निर्माणार्थं भूमिपूजनम् अथ शिलान्यासं कुर्यात्। ततः परम् असौ पीटर हॉफम् इति अभिनन्दन समारोहे अपि सम्मिलितः भवेत्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां केन्द्रीय मन्त्रिमण्डलस्य समुपवेशनं समाचरितं, यत्र महत्वपूर्णाः 3 निर्णयाः गृहीतं गताः। केन्द्रीय मन्त्रिमण्डलस्य निर्णयानां विषये सूचयन् केन्द्रीय मन्त्री अश्विनी वैष्णवः कथितवान् यत् 27-2000 वर्षे देशे जनगणना भविष्यति इति। एतदर्थं भूयोऽपि 700-11 कोटि राश्यै स्वीकृतिः प्रदत्तं गता अस्ति। निर्णयानुगुणं द्वितीयस्तु कोपरा इत्येतदर्थं दीर्घ न्यूनतम समर्थन मूल्ये वृद्ध्यर्थम् अथ तृतीयम् अन्तिमं च कृष्णाङ्गारस्य उत्पादनाय कोल सेतु विंडो इत्येतदर्थमपि अभिस्वीकृतिः प्रदत्तं गता। सेंसस 2027 जो कि एक बहुत बड़ी एक्सरसाइज है और विश्व की सबसे बड़ी एडमिनिस्ट्रेटिव और स्टैटिस्टिकल एक्सरसाइज मानी जाती है, उसके लिए बजट अप्रूव हुआ है 11,718 करोड़ रुपीस का। दूसरा, कोल सेक्टर में यानी हमारी एनर्जी सिक्योरिटी के लिए बड़ा रिफॉर्म किया गया है कोल सेतु के माध्यम से। और तीसरा, किसानों के वेलफेयर के लिए माननीय प्रधानमंत्री जी की सरकार प्रतिबद्ध है और 11 वर्षों में कई बड़े स्टेप्स लिए हैं। उसी कड़ी में आज एक बहुत बड़ा सेफ्टी नेट का
एमएसपी कोपरा के लिए अप्रूव हुई है। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य थाईलैंड कंबोडिया इत्यनयोः संघर्षविराम कारणाय घोषणा प्रधानमन्त्रिभ्यां सह आलपितवान्। तत्रैव दूरभाषे संवादान्ते अवरोधनाय अपि निर्णयः जातः। काशी विश्वनाथ धाम परिसरस्य नवनिर्माणस्य 4 वर्षाणि पूरितं गतानि। 21-2000 वर्षे डिसेम्बर मासस्य 13 दिनाङ्के एव प्रधानमन्त्री नरेन्द्र मोदी भव्य काशी धाम परिसरस्य नवनिर्माणस्य उद्घाटनं कृतवान् आसीत्। काशी विश्वनाथ धाम परिसरस्य नवनिर्माणस्य अथ वर्षपूर्तिमुपलक्ष्य काशी विश्वनाथ धाम परिसरः भव्यतया सुसज्जितः अस्ति। अत्र अवसरे काशी विश्वनाथ धाम परिसरे विशेष पूजनं, भजन प्रस्तुतिः, सांस्कृतिक कार्यक्रमाः च आयोज्यमानाः सन्ति। तत्रैव काशी विश्वनाथ धाम्नः नवनिर्माणस्य 4थीं वर्षपूर्तिमुपलक्ष्य तत्र काशी विश्वनाथ मन्दिरे स्थिते पञ्चमुखीत्याख्ये भगवतः गणेशस्य प्राङ्गणे चिरञ्जीवी इत्याख्येन विशेष धार्मिकानुष्ठानेन सहैव अन्याः अपि धार्मिकगतिविधयः समायोजितं गताः। अत्र नवग्रहपूजनं, मृत्युञ्जयपूजनं, गणेशपूजनं, वरुणपूजनं, हनुमान चालीसा इत्येतस्य पाठः, रामरक्षास्तोत्रपाठः, चण्डीपाठः, महामृत्युञ्जययज्ञं, शिवपञ्चाक्षरजपः इत्यादीनि धार्मिकानुष्ठानानि विधिविधानपुरस्सरं समनुष्ठितं गतानि। शास्त्रानुसारं सप्त चिरंजीविषु परशुराम, विभीषण, हनुमान, महर्षि वेदव्यास, कृपाचार्याश्वत्थामाः सन्ति। एते सप्त चिरंजीविनः दिव्य शक्ति संपन्नाः सन्ति। अथ मान्यतानुसारं वर्तमानसमये अपि सप्त चिरंजीविनाम् एतेषां सत्ता पृथिव्यामस्ति। चिरंजीवी इत्येतस्य वैदिकानुष्ठानस्य सञ्चालनं विश्वेश्वर शास्त्री द्रविडः विहितवान्। अत्रान्तरे तदीयः सहयोगिनः ब्रह्मचारिणः अपि आसन्। शास्त्रीवर्येण सह संवादं साधितवान् अस्माकं संवाददाता मनीषः वाजपेयी इत्येषः। यथा प्रार्थना श्लोकेषु उक्तम् अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः सप्तैतान् यः स्मरेन् नित्यं मार्कण्डेयमथाष्टकम् जीवेद्वर्षशतं सागरम् अपमृत्युविवर्जितः। अपमृत्योः निवारणाय चिरजीविनाम् अनुग्रहः अत्यन्तम् आवश्यकः। तदर्थं चिरजीविनां पूजनं विधीयते। तथैव प्रजापतेः, मातापित्रोः, कुलदेवतानां, विघ्नेशस्य, प्रह्लादस्य, षष्ठीदेव्याश्च पूजनं। येन किं भवति? षष्ठीदेव्याः पूजनेन रक्षा भवति। त्रैलोक्ये यानि भूतानि स्थावराणि चराणि च ब्रह्मविष्णुशिवैः सार्धं रक्षां कुर्वन्तु तानि मे। क्रीडावार्तायां तावत् अंडर-19 एशिया चषक स्पर्धायां भारतस्य भव्यं प्रदर्शनं सञ्जातम्। प्रथमे द्वन्द्वे यूएई इत्येतद्दलं 34,200 धावनाङ्कैः पराभूतं। वैभव सूर्यवंशी सर्वाधिक षट्कानि तत्र समर्जितवान् इत्यवधेयम्। प्रियाः वीक्षकाः, संस्कृत संवलितस्य साप्ताहिकस्य वार्तावली इत्येतस्य कार्यक्रमस्य प्रसारणम् अद्य सायं 7:30 भविष्यति। अथापि श्वः प्रातः एतस्यैव कार्यक्रमस्य पुनः प्रसारणं प्रातः 7 स्यात् इति अवधारयन्तु। मुत्सुके वाङ्कमुपैति सिद्धिः
वाल्मीकि जी की विशेषता ये है कि वो भगवान श्री राम का जो आर्थिक चिंतन है, राजनीतिक चिंतन है और कूटनीतिक चिंतन है, उसे बिल्कुल स्पष्ट शब्दों में उसकी व्याख्या करते हैं। स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः। साम्प्रतं प्रवाहि वार्ताः। अद्य संसद भवन परिसरे संजातस्य आतंकि समाक्रमणस्य 24तमी वर्षपूर्तिः अस्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी अथ अन्ये अपि गणमान्याः संसद भवन परिसरे वीरताङ्गतेभ्यः श्रद्धाञ्जलिम् अर्पयेयुः। गृहमन्त्रिणः अमितशाहस्य अद्य छत्तीसगढ़ यात्रा। बस्तर ओलम्पिक समापन समारोहं सम्बोधयेत् असौ। आत्मसमर्पणं कृतवतां नक्सल हिंसा प्रभावित परिवाराणां सदस्याः अपि सम्मिलिताः भवन्ति। निर्वाचनायोगः पश्चिमबंगाले कार्यरत निर्वाचनाधिकारिणां सुरक्षां सुनिश्चेतुम् उक्तवान्। SIR इत्येतस्मिन् कर्मणि रतेषु निर्वाचनाधिकारिषु BLO इत्येतेषु च यदि आक्रमणं भवति तर्हि तत्कालमेव FIR अर्थात् प्राथमिकी पञ्जीकृता भविष्यति। संयुक्तराज्यामेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येतस्य थाईलैंड कंबोडिया इत्येतयोः संघर्षविरामं कारणाय घोषणा। दूरभाषे संवादान्ते अवरोधाय निर्णयः। क्रीडावार्तायाम् अंडर-19 एशिया चषक स्पर्धायां भारतस्य भव्यं प्रदर्शनम्। प्रथमे द्वन्द्वे UAE इत्येतद्दलं धावनाङ्कैः तत्र पराभूतं। वैभव सूर्यवंशी सर्वाधिकषट्कानि समर्जितवान्। एतेन सहैव वार्तासंस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।